સ્વમુખે શ્રી યમુનાજીને નિરખતા નિરખતા આપના હૃદયમાં જે ધીર ગંભીર સરળ નિશ્ચલ ભાવથી વહેતા લોકોનું કલ્યાણ કરતા દયાના સાગર પુષ્ટિજીવોને શ્રી ઠાકોરજીને સોંપતા અતિ ઉદાર કરુણામય એવા શ્રી યમુનાજી વિશે તેના ગુણો વિશે આપે એક સુંદર શ્લોક ની રચના કરી જેને આજે આપણે સૌ શ્રી યમુનાષ્ટકના પાઠથી

मुरारीपदपङ्कज स्फुरद मन्दरेणोत्कटां तटस्तनवकान प्रकटमोद पुष्पाम्बुना सुरासुरसुपूजित स्मरपितुः श्रियं विभ्रतिम्

जयति पद्मबन्धो सुता भुवं भुवनपावने मदिगतामणिकस्वनैः प्रियाभिरिव सेवितां शुकमयूरहंसादिभिस्तरङ्गभुजकङ्कणा प्रकटमुक्तिका वालुका नितम्बतटसुन्दरीं नमतकृष्णतुर्यप्रिया अनन्तगुणभूषिते शिवविरञ्चिदेव स्तुते घनाघननिभे सदा ध्रुवपराशराभीष्टदे विशुद्धमथुरातटे सकलगोपगोपीवृते कृपा जलधिसंश्रिते मम मनः सुखं भावय यया चरणपद्मजा मुररिपोः प्रियं भावुका भवत् सकलसिद्धिदा से सेवता तया मिया कमलझा सपत्नी वयत् हरिप्रियकलिन्दिया मनसि मे सदा स्थीयता नमोऽस्तु यमुने सदा तव चरित्रमद्यद्भुतम् न जातु यमयातना भवति ते पयः पानत यमोऽपि भगिनी सुतान् कथमुहन्ति दुष्टानपि प्रिया भवति सेवनात् तव हरे यथा गोपिका ममास्तु तव सन्निधो तनुनव त्वमे तावता न दुर्लभतमारति मुररिपो मुकुन्द प्रिये अतो परं सङ्गमात् तवेव भुवि कीर्तिता न तु कदापि पुष्टे स्थितेः स्तुति तव करोति कः कमलं प्रिये हरे अरदनुसेव्या भवति सौख्य मुक्षत इयं तव कथादिका सकलगोपिका सङ्गम् स्मरश्रमझलाणुभिः सकलगात्र जे सङ्गम तवाष्टकमिदं मुदा पठति सूर्यसूते सदा समस्तदुरितक्षयो भवति वै मुकुन्देरति तया सकलसिद्धियो मुररिपुश्च सन्तुष्यति स्वभाव भवेत् वदति वल्लभः श्रीहरे स्वभाव भवेत् वदति वल्लभः श्रीहरे स्वभाव भवेत् वदति वल्लभः श्रीहरे इति श्रीमधुवल्भाचार्यविरचितं श्रीयमुनाष्टकं सम्पूर्णम् श्यामसुन्दर श्रियमुने महराणि की जय